श्री महामृत्युञ्जय स्तोत्रम्। रुद्रं पशुपतिं स्थाणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालघ्नं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिव सन्निधौ तस्य मृत्युभयं नास्ति न अग्निचौरभयं क्वचित्। शतार्वतं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्म बन्धनैः। तावकस्त्वद्गतः प्राणस्त्वा चित्तोऽहं सदा मृड। इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। इति महामृत्युञ्जय स्तोत्रम्।